गणेशाय नमः। घृणिसूर्याय नमः। सूर्यस्तुतिः। प्रातःकाले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते। सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम्। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः। जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्। अञ्चतीत्यात्मनो लक्ष्मो यस्मिन् स्पष्टं विभाषते। स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः। सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणम् यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम्। यस्यैव तपनाद्वृष्टिर्वृष्टेरन्नं ततः प्रजाः प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम्। सोऽयतेनैन विश्वं यत् सविता तेन कथ्यते। सर्वसृष्टे कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्याद् भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्। यत्प्रभासान्ति दारात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्म श्रुतिभिर्गीयते मुहुः। एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमम् गमयत्यत्सतः सच्च तं सूर्यं प्रणतोऽस्म्यहम्। ओमिति स्वरन्नेति स सूर्य इति कथ्यते। स्वरूपं योदिसत्येवं तं सूर्यं प्रणतोऽस्म्यहम्। रज्जुसर्पस्य रज्जुरिः सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। तथैकस्मिद्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभास्तं सूर्यं प्रणतोऽस्म्यहम्। यथैव व्योम्नि नीलत्वं यथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्। प्रद्योतनाश्च खद्योतो लोकबन्धुस्त्रयीतनुः इत्यादिनामधर्तायस्तं सूर्यं प्रणतोऽस्म्यहम्। मित्राय रवये तुभ्यं सूर्यायामिततेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे। खगाय पूष्णे भर्गाय स्वर्णगर्भाय ते नमः। नमो मरीचये तुभ्यमादित्याय नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिस्वरूपाय नमो वै जातवेदसे। सहस्ररश्मये तुभ्यं घृणिने च नमो नमः। हिरण्मयाय दिव्याय नमो वै दिव्यचक्षुषे। मार्ताण्डाय नमस्तुभ्यं नमोद्युमणये निशम्। चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे। नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च। पाहि मे पुरुतो नित्यं। पृष्ठतोऽधस्तथोर्ध्वतः वामतस्तव्यतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः। आवयोरन्तरं नास्ति चावां सच्चित्सुखात्मकौ। आरोग्यमैश्वर्यमपारविद्यां सद्बुद्धिमेवं च सतां सुसङ्गमम् भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुतिपाठतश्च। प्रातःकाले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते। सायङ्काले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम्। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः। जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्। अञ्चतीत्यात्मनो लक्ष्मो यस्मिन् स्पष्टं विभाषते। स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः। सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणं यस्मात् तेजप्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम्। यस्यैव तपनाद्वृष्टिर्वृष्टेरन्नं ततः प्रजाः प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम्। सोऽयतेनैन विश्वं यत् सविता तेन कथ्यते। सर्वसृष्टे कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्याद् भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्। यत्प्रभासान्ति दारात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्म श्रुतिभिर्गीयते मुहुः। एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमं गमयत्यत्सतः सच्च तं सूर्यं प्रणतोऽस्म्यहम्। ओमिति स्वरन्नेति स सूर्य इति कथ्यते। स्वरूपं योजिसत्येवं तं सूर्यं प्रणतोऽस्म्यहम्। रज्जुसर्पस्य रज्जुरिः सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। तथैकस्मिद्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभास्तं सूर्यं प्रणतोऽस्म्यहम्। यथैव व्योम्नि नीलत्वं यथा नीलं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्। प्रद्योतनाश्च खद्योतो लोकबन्धुस्त्रयीतनुः इत्यादिनामधर्तायस्तं सूर्यं प्रणतोऽस्म्यहम्। मित्राय रवये तुभ्यं सूर्यायामिततेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे। खगाय पूष्णे भर्गाय स्वर्णगर्भाय ते नमः। नमो मरीचये तुभ्यमादित्याय नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिस्वरूपाय नमो वै जातवेदसे। सहस्ररश्मये तुभ्यं घृणिने च नमो नमः। हिरण्मयाय दिव्याय नमो वै दिव्यचक्षुषे। मार्ताण्डाय नमस्तुभ्यं नमोद्युमणये निशम्। चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च। पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः वामतस्तव्यतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः। आवयोरन्तरं नास्ति चावां सच्चित्सुखात्मकौ। आरोग्यमैश्वर्यमपारविद्यां सद्बुद्धिमेवं च सतां सुसङ्गमम् भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुतिपाठतश्च। प्रातःकाले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते। सायङ्काले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम्। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः। जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्। अञ्चतीत्यात्मनो लक्ष्म यस्मिन् स्पष्टं विभाषते। स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः। सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणम् यस्मात् तेजप्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम्। यस्यैव तपनाद्वृष्टिर्वृष्टेरन्नं ततः प्रजाः प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम्। सोऽयतेनैन विश्वं यत् सविता तेन कथ्यते। सर्वसृष्टे कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्याद् भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्। यत्प्रभासान्ति दारात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्म श्रुतिभिर्गीयते मुहुः। एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमं गमयत्यत्सतः सच्च तं सूर्यं प्रणतोऽस्म्यहम्। ओमिति स्वरन्नेति स सूर्य इति कथ्यते। स्वरूपं योदिसत्येवं तं सूर्यं प्रणतोऽस्म्यहम्। रज्जुसर्पस्य रज्जुरेः सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। तथैकस्मिद्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभास्तं सूर्यं प्रणतोऽस्म्यहम्। यथैव व्योम्नि नीलत्वं यथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्। प्रद्योतनाश्च खद्योतो लोकबन्धुस्त्रयीतनुः इत्यादिनामधर्तायस्तं सूर्यं प्रणतोऽस्म्यहम्। मित्राय रवये तुभ्यं सूर्यायामिततेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे। खगाय पूष्णे भर्गाय स्वर्णगर्भाय ते नमः। नमो मरीचये तुभ्य। मादित्याय नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिस्वरूपाय नमो वै जातवेदसे। सहस्ररश्मये तुभ्यं घृणिने च नमो नमः। हिरण्मयाय दिव्याय नमो वै दिव्यचक्षुषे। मार्ताण्डाय नमस्तुभ्यं नमोद्युमणये निशम्। चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे। नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च। पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः वामतस्तव्यतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः। आवयोरन्तरं नास्ति चावां सच्चित्सुखात्मकौ। आरोग्यमैश्वर्यमपारविद्यां सद्बुद्धिमेवं च सतां सुसङ्गमम्। भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुतिपाठतश्च। प्रातःकाले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते। सायङ्काले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम्। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः। जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्। अञ्चतीत्यात्मनो लक्ष्म यस्मिन् स्पष्टं विभाषते। स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः। सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणम्। यस्मात् तेजप्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम्। यस्यैव तपनाद्वृष्टिर्वृष्टेरन्नं ततः प्रजाः। प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम्। सोऽयतेनैन विश्वं यत् सविता तेन कथ्यते। सर्वसृष्टे कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु। यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्। यत्प्रभासान्ति दारात्रौ चन्द्रे तारागणेषु च। निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्म श्रुतिभिर्गीयते मुहुः। एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमम्। गमयत्यत्सतः सच्च तं सूर्यं प्रणतोऽस्म्यहम्। ओमिति स्वरन्नेति स सूर्य इति कथ्यते। स्वरूपं योदिसत्येवं तं सूर्यं प्रणतोऽस्म्यहम्। रज्जुसर्पस्य रज्जुरिः सत्यरूपं यथा तथा। विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। तथैकस्मिद्विचन्द्रत्वं तथैवाज्ञानयोगतः। यस्मिन् जीवेश्वराभास्तं सूर्यं प्रणतोऽस्म्यहम्। यथैव व्योम्नि नीलत्वं यथा नीरं मरुस्थले। यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्। प्रद्योतनाश्च खद्योतो लोकबन्धुस्त्रयीतनुः इत्यादि। धर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम्। मित्राय रवये तुभ्यं सूर्यायामिततेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे। खगाय पूष्णे भर्गाय स्वर्णगर्भाय ते नमः। नमो मरीचये तुभ्यमादित्याय नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिस्वरूपाय नमो वै जातवेदसे। सहस्ररश्मये तुभ्यं घृणिने च नमो नमः। हिरण्मयाय दिव्याय नमो वै दिव्यचक्षुषे। मार्ताण्डाय नमस्तुभ्यं नमोद्युमणये निशम्। चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे। नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च। पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः वामतस्तव्यतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः। आवयोरन्तरं नास्ति चावां सच्चित्सुखात्मकौ। आरोग्यमैश्वर्यमपारविद्यां सद्बुद्धिमेवं च सतां सुसङ्गमम्। भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुतिपाठतश्च। प्रातःकाले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते। सायङ्काले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम्। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः। जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्। अञ्चतीत्यात्मनो लक्ष्मो यस्मिन् स्पष्टं विभाषते। स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः। सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणं यस्मात् तेजप्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम्। यस्यैव तपनाद्वृष्टिर्वृष्टेरन्नं ततः प्रजाः। प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम्। सोऽयतेनैन विश्वं यत् सविता तेन कथ्यते। सर्वसृष्टे कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्याद् भवन्ति भूतानि सूर्येण पालितानि तु। यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्। यत्प्रभासान्ति रात्रौ चन्द्रे तारागणेषु च। निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्म श्रुतिभिर्गीयते मुहुः। एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमं। गमयत्यत्सतः सच्च तं सूर्यं प्रणतोऽस्म्यहम्। ओमिति स्वरन्नेति स सूर्य इति कथ्यते। स्वरूपं यो दिशत्येवं तं सूर्यं प्रणतोऽस्म्यहम्। रज्जुसर्पस्य रज्जुरिः सत्यरूपं यथा तथा। विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। तथैकस्मिद्विचन्द्रत्वं तथैवाज्ञानयोगतः। यस्मिन् जीवेश्वराभास्तं सूर्यं प्रणतोऽस्म्यहम्। यथैव व्योम्नि नीलत्वं यथा नीरं मरुस्थले। यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्। प्रद्योतनाश्च खद्योतो लोकबन्धुस्त्रयितनुः इत्यादिनामधर्तायस्तं सूर्यं प्रणतोऽस्म्यहम्। मित्राय रवये तुभ्यं सूर्यायामिततेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे। खगाय पूष्णे भर्गाय स्वर्णगर्भाय ते नमः। नमो मरीचये तुभ्यमादित्याय नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिस्वरूपाय नमो वै जातवेदसे। सहस्ररश्मये तुभ्यं घृणिने च नमो नमः। हिरण्मयाय दिव्याय नमो वै दिव्यचक्षुषे। मार्ताण्डाय नमस्तुभ्यं नमोद्युमणये निशम्। चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे। नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च। पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः वामतस्तव्यतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः। आवयोरन्तरं नास्ति चावां सच्चित्सुखात्मकौ। आरोग्यमैश्वर्यमपारविद्यां सद्बुद्धिमेवं च सतां सुसङ्गमम्। भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुतिपाठतश्च। प्रातःकाले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते। सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम्। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः। जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्। अञ्चतीत्यात्मनो लक्ष्म यस्मिन् स्पष्टं विभाषते। स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः। सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणम्। यस्मात् तेजप्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम्। यस्यैव तपनाद्वृष्टिर्वृष्टेरन्नं ततः प्रजाः। प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम्। सोऽयतेनैन विश्वं यत् सविता तेन कथ्यते। सर्वसृष्टे कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु। यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्। यत्प्रभासान्ति दारात्रौ चन्द्रे तारागणेषु च। निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्म श्रुतिभिर्गीयते मुहुः। एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमम्। गमयत्यत्सतः सच्च तं सूर्यं प्रणतोऽस्म्यहम्। करोम्यहम्। य ओमिति स्वरन्नेति स सूर्य इति कथ्यते। स्वरूपं योधिसत्येवं तं सूर्यं प्रणतोऽस्म्यहम्। रज्जुसर्पस्य रज्जुरेः सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। तथैकस्मिद्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभास्तं सूर्यं प्रणतोऽस्म्यहम्। यथैव व्योम्नि नीलत्वं यथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्। प्रद्योतनाश्च खद्योतो लोकबन्धुस्त्रयितनोः इत्यादिनामधर्तायस्तं सूर्यं प्रणतोऽस्म्यहम्। मित्राय रवये तुभ्यं सूर्यायामितचेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे। खगाय पूष्णे भर्गाय स्वर्णगर्भाय ते नमः। नमो मरीचये तुभ्यमादित्याय नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिस्वरूपाय नमो वै जातवेदसे। सहस्ररश्मये तुभ्यं घृणिने च नमो नमः। हिरण्मयाय दिव्याय नमो वै दिव्यचक्षुषे। मार्ताण्डाय नमस्तुभ्यं नमोद्युमणये निशम्। चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे। नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च। पाहि मे पुरुतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः वामतस्तव्यतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः। आवयोरन्तरं नास्ति चावां सच्चित्सुखात्मकौ। आरोग्यमैश्वर्यमपारविद्यां सद्बुद्धिमेवं च सतां सुसङ्गमम्। भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुतिपाठतश्च। प्रातःकाले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते। सायङ्काले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम्। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः। जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्। अञ्चतीत्यात्मनो लक्ष्म यस्मिन् स्पष्टं विभाषते। स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः। सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणम् यस्मात् तेजप्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम्। यस्यैव तपनाद्वृष्टिर्वृष्टेरन्नं ततः प्रजाः प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम्। सोऽयतेनैन विश्वं यत् सविता तेन कथ्यते। सर्वसृष्टे कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्याद् भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्। यत्प्रभासान्ति दारात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं। तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्म श्रुतिभिर्गीयते मुहुः। एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमम्। गमयत्यत्सतः सच्च तं सूर्यं प्रणतोऽस्म्यहम्। ओमिति स्वरन्नेति स सूर्य इति कथ्यते। स्वरूपं योदिसत्येवं तं सूर्यं प्रणतोऽस्म्यहम्। रज्जुसर्पस्य रज्जुरिः सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। तथैकस्मिद्विचन्द्रत्वं तथैवाज्ञानयोगतः। यस्मिन् जीवेश्वराभास्तं सूर्यं प्रणतोऽस्म्यहम्। यथैव व्योम्नि नीलत्वं यथा नीरं मरुस्थले। यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्। प्रद्योतनाश्च खद्योतो लोकबन्धुस्त्रयीतनुः इत्यादिनामधर्तायस्तं सूर्यं प्रणतोऽस्म्यहम्। मित्राय रवये तुभ्यं सूर्यायामितचेजसे। नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे। खगाय पूष्णे भर्गाय स्वर्णगर्भाय ते नमः। नमो मरीचये तुभ्यमादित्याय नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च। नमो ज्योतिस्वरूपाय नमो वै जातवेदसे। सहस्ररश्मये तुभ्यं घृणिने च नमो नमः। हिरण्मयाय दिव्याय नमो वै दिव्यचक्षुषे। मार्ताण्डाय नमस्तुभ्यं नमोद्युमणये निशम्। चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे। नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च। पाहि मे पुरुतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः। वामतस्तव्यतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः। आवयोरन्तरं नास्ति चावां सच्चित्सुखात्मकौ। आरोग्यमैश्वर्यमपारविद्यां सद्बुद्धिमेवं च सतां सुसङ्गमम्। भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुतिपाठतश्च।